Rudraya Veera, Rudraya Rudra, Rudraya Ghora, Rudraya Ghora, Rudraya Ardhanga, Rudraya Andha, Rudraya Brahmanda, Rudraya Chanda, Rudraya Prachanda, Rudraya Thanda, Rudraya Shura, Rudraya Veera, Rudraya Bhava, Rudraya Bhima, Rudraya Atala, Rudraya Vidala, Rudraya Sudala, Rudraya Mahadala, Rudraya Sadala, Rudraya Taladala, Rudraya Patala, Rudraya Namo Namah. Om Bhairava Rudraya Maha, Rudraya Kala, Rudraya Kalpanda, Rudraya Veera, Rudraya Rudra, Rudraya Ghora, Rudraya Ghora. Pavitra pavitro va sarvaga sangato divaya smarit punarikaksham svayabhyantana suci om punarikaksha punato om punarikaksha punato om maha pristarisi sutalam chanda kurumo devata asana pavitra karane viniyogah Om Prithivi Tvaya Dhrta Loka Devi Tam Vishna Dhrta Tam Chadharamyam Nityam Pavitram Kuru Chashanam Om Samundra Vasane Devi Parvata Istana Mandite Vishnupati Namastubhyam Padaspar Sachimaswame Ano Vadara Kratavo Janta Vishvato Dabdaso Aparita Savudvidaha Devano Jatha Sadamidvide Asannaprayu Rakshitaro Dive Dive Devanam Madraso Madireju Yatan Devana Gurati Ravino Nivartatam Devana Gosakyam Upase Dima Bayan Devana Ayu Pratiranto Jiva Sitan Kurvaya Nibida Humahe Bayam Bhagam Midramaditim Daksham Shri Ramma Arjamadam Varunagam Somam Shvina Sarasvatina Shubhagamayaskarata Tanno Bhato Mayo Bhato Vika Jan Tanno Mata Prithivi Tadvidat Yohu Tadravana Somasudo Mayo Bhumasta Shvina Sridu Tandrnya Yubham Tamishanan Jagatastastu Gajupatin Diyan Chinvamavasi Humahe Bhayambhapukhano Jata Vita Samasar Vridhi Rakshita Payura Dabda Swastai Swastina Indro Vridha Shravaha Swastina Puka Vishwaveda Swastina Starcho Arishta Nimi Swastino Brihaspati Dadhatu Vighadashma Maruta Prishni Matara Subhanjavano Vidati Kujagumaya Arnijivamanamaha Sura Jakshasu Vishveno Deva Avasagamanya Madran Karne Vih Srinuya Madeva Madran Bakshima Chavidya Jatra Stirai Angai Tushtuva Kusastanu Hrivyashe Mahideva Hitam Jadayo Satamin Sharado Antideva Jatra Nashtakara Jara Santanu Namma Putra So Jatra Vitaro Bhavanti Imano Madhyari Rikata Yurganto Aditi Yuraditi Andari Chamaditi Mata Sapita Saputra Vishve Deva Aditi Pancha Jana Aditi Jattam Aditi Janitam Madhyo Shanti Randari Chego Shanti Prithivi Shanti Rapa Shanti Rukhadaya Shanti Vanaspataya Shanti Vishve Deva Shanti Brahma Shanti Sarvatko Shanti Shanti Reva Shanti Sama Shanti Reni Jato Yataha Samiha Setatano Avayam Kuru Shanna Kuru Prajabhyo Vayanna Pashubhyaha Gananandva Ganapadiko Avamai Priyanandva Priyapadiko Avamai Nidhinandva Nidhipadiko Avamai Vasumava Aham Jani Garvadama Vamajasi Garvadama Ambe Ambikem Balikena Manayati Kashana Shashastashuvakaha Subhadrikan Kampi Lavasi Nimma Sushantir Bhavatu
देवताभ्यो नमः ओम वास्तु देवताभ्यो नमः ओम स्थान देवताभ्यो नमः ओम सर्वेभ्यो देवीभ्यो नमः ओम सर्वेभ्यो तीर्थेभ्यो नमः ओम पशुपतिनाथाय नमो नमः ओम ईश्वरी देव्यै नमो नमः दुर्गा भवानी देव्यै नमो नमः अद गणपति ध्यानम ओम समकासैकदन्तस्य कपिलो गजकर्णकः लंबोदरश्च विकटो विघ्ननाशो विनायक धूम्रकेतुर्गणाध्यक्षो भालचंद्र विज्ञाननः द्वादशैतानि नामानि या परिश्रियादपि विद्यारम्भे विवाहे च प्रवेशे निर्मे तथा संग्रामे संकटे चैव विघ्नश्चेन्द्राये शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्ते अभीप्सितार्थ सिद्धार्थं नियुक्तो यस्त्रासुरैः सर्वविघ्नहर तस्मै गणाधिपतये नमः सर्वावस्थांग तो विवाह यह स्मरित पुंडरीकाक्ष सवायाभ्यंतर शुचिः सर्वं शुचिः पुंडरीकाक्षः पुनातुम् ॐ मां पितृविष्णुस्तावारोणक्षरं विष्णुरेव च योगश्रमचैव सर्वमिष्टमयं जगदैवं ग्रहगणगुणविशेषणविशिष्टायां शुभपुण्यधौ ॐ मा वत्सगुणोत्पन्नस्य तथा च सन्तोषनामशरमा प्रतिनिधिस्वरूपम् सकलयजमानस्य प्रतिनिधिस्वरूप भूत्वा पूर्वोच्चारितसङ्कल्पानुसारेण दीपकलशगणेशपूजन तथा च ब्रह्माविष्णुदेवतानां पूजन ब्रह्माविष्णुप्रजापतिदेवतानां पूजन तथा कलशलिङ्गानां पूजन तथा च अग्निसंस्कार आदि कर्म एकतन्त्रेण अहं करिष्ये ॐ आदौ दीपपूजनम् ॐ आदौ गणपतिपूजनम् गणानान्त्वा गणपतिकुं हवामहे प्रियानान्त्वा प्रियपतिकुं हवामहे निधीनान्त्वा निधिपतिकुं हवामहे वसोमम् अहमजानि गर्भदमात्मजासि गर्भदम् विघ्नहर्ता गणेशाय सङ्घाय सपरिवाराय नमो नमः ध्याये ध्यायामि आवाहयामि पूजयामि सर्वोपचारार्थे गन्धाक्षतपुष्पाणि समर्पयामि लम्बोदर नमस्तुभ्यं सत्तं मोदकप्रियं निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा विघ्नहर्ता गणेशाय सङ्घाय सपरिवाराय नमः पूजितोऽसि क्षमस्व दीपपूजनम् ॐ अग्निर्ज्योतिर्ज्योतिरग्निः स्वाहा सूर्यो ज्योतिर्ज्योतिः सूर्याः स्वाहा अग्निर्वर्चो ज्योतिर्वर्चः स्वाहा सूर्यो वर्चो ज्योतिर्वर्चः स्वाहा ज्योतिः सूर्याः सूर्यो ज्योतिः स्वाहा कर्मसाक्षिणे दीपनारायणाय नमः सर्वोपचारार्थे गन्धाक्षतपुष्पाणि समर्पयामि नमस्करोमि ॐ दीपनारायणाय नमः शुभं भवतु कल्याणम् आरोग्यं धनसम्पदाम् आत्मबुद्धिप्रकाशाय दीपज्योतिर्नमोऽस्तुते कर्मसाक्षिणे दीपनारायणाय नमः प्रार्थनापूर्वकं च नमस्करोमि पूजितोऽसि क्षमस्व ब्रह्मा विष्णु प्रजापति देवतानां पूजनम् ॐ जत्ते पवित्रमर्चिक्षग्ने विततमन्तरा ब्रह्मतेन पुनातु मां ॐ भूर्वास्वाहा ब्रह्मणे नमः ब्रह्माणम् ध्यायामि आवाहयामि इहागच्छ इहतिष्ठ यावत् पूजां करोमि तावत् त्वं सुस्थिरो भव सुप्रसन्नो सुवरदो भव अथ प्रार्थयेत यथा चतुर्मुखो ब्रह्मा सर्वदेव पितामहाः तथा त्वं मम कर्मेऽस्मिन् मण्डलेऽस्मिन् स्थिरो भव ॐ भूर्वा स्वाहा दक्षिणदिशे ब्रह्मणे नमः पूजितोऽसि क्षमस्व ॐ इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य वाक्सुरे स्वाहा ॐ भूर्वा स्वाहा विष्णवे नमः विष्णुम् इहागच्छ इहतिष्ठ यावत् पूजां करोमि तावत् त्वं सुस्थिरो भव सुप्रसन्नो सुवरदो भव विष्णवे नमः ध्यायामि आवाहयामि अध प्रार्थयेत सशङ्कचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीर्विहेक्षणं सहारवक्षस्थलकौस्तुभश्रियं नमामि विष्णुं शिरसा चतुर्भुजम् ॐ भूर्वा स्वाहा विष्णवे नमः प्रार्थनापूर्वकं च नमस्करोमि पूजितोऽसि क्षमस्व ॐ प्रजापतेन त्वदेतान्यन्यो विश्वारूपाणि परितापभूव यत्कामास्ते जुहुमस्तन्नो अस्तु पयश्यामपतयो रयीणाम् ॐ भूर्वा स्वाहा प्रजापतये नमः प्रजापतिम् इहागच्छ इहतिष्ठ यावत् पूजां करोमि तावत् त्वं
सुस्थिरोभव सुप्रसन्नोऽसु वरदोभव ॐ प्रजापतये नमः प्रजापतिं ध्यायामि आवाहयामि प्रार्थना पूर्वकं नमस्करोमि प्रजापतिश्चरति गर्वे अन्तरजायमानो बहुधा विजायते तस्य जोनिं परिपश्यन्ति धीरास्तस्मिन् हतस्तुर्भुवनानि विश्वा प्रजापतये नमः पूजितोऽसि क्षमस्व चतुर्कलशदेवतानां पूजनम् ॐ आदौ पूर्वकलशदेवतानां पूजनम् ॐ अग्निमीळे पुरोहितं यज्ञस्य मृत्युजं होतारं रक्तधातवम् पूर्वकलशे ऋग्वेदाय नमः ऋग्वेदम् इहागच्छ इह तिष्ठ यावत् पूजां करोमि तावत् त्वं सुस्थिरो भव सुप्रसन्नो सुवरदो भव अथ प्रार्थयेत ॐ ऋग्वेद पद्मपत्राक्ष गायत्र सोमदैवतः अत्रिगोत्रस्तु विप्रेन्द्र ऋत्तिक्त्वं मे मखे भव पूर्वकलशे ऋग्वेदाय नमः पूजितोऽसि क्षमस्व ॐ समिधाग्निन्दुवस्यत घृतैर्बोधयत इतिम् अस्मिन्नभियाजुहोतनं ॐ भूर्वा स्वाहा दक्षिणकलशे यजुर्वेदाय नमः ॐ दक्षिणकलशे यजुर्वेददेवतानां पूजनम् ॐ समिधाग्निन्दुवस्यत घृतैर्बोधयत इतिम् अस्मिन्नभियाजुहोतनं दक्षिणकलशे यजुर्वेदाय नमः यजुर्वेदं ध्यायामि आवाहयामि इहागच्छ इह तिष्ठ यावत् पूजां करोमि तावत् त्वं सुस्थिरो भव अथ प्रार्थयेत कातराक्षो यजुर्वेदस्त्रष्टुभो विष्णुदेवतः काश्यपेयस्तु विप्रेन्द्र ऋत्तिक्त्वं मे मखे भव दक्षिणकलशे यजुर्वेदाय नमः पूजितोऽसि क्षमस्व ॐ पश्चिमकलश सामवेददेवतानां पूजनम् ॐ अग्न आयाहि वीतैर्गणानो हव्यदातये नियोदाधत्सि वर्हिषि ॐ भूर्वा स्वाहा पश्चिमकलशे सामवेद इहागच्छ इह तिष्ठ यावत् पूजां करोमि तावत् त्वं सुस्थिरो भव सुप्रसन्नोऽसु वरदो भव ॐ भूर्वा स्वाहा सामवेद पश्चिमकलशे सामवेदाय नमः अथ प्रार्थयेत ॐ सामवेदस्तु लिङ्गाक्षो जागृत शक्रदैवतः भारद्वाजस्तु विप्रेन्द्र ऋत्तिक्त्वं मे मखे भव पश्चिमकलश सामवेदाय नमः पूजितोऽसि क्षमस्व उत्तरकलश अथर्ववेददेवतानां पूजनम् ॐ षण्णो ओ देवी रविष्टय आपो भवन्तु पीतये षण्णो ओ रविस्रवन्तु नः ॐ भूर्वा स्वाहा उत्तरकलश अथर्ववेदाय नमः अथर्ववेदम् इहागच्छ इह तिष्ठ यावत् पूजां करोमि तावत् त्वं सुस्थिरो भव सुप्रसन्नोऽसु वरदो भव ॐ अथर्ववेदाय नमः अथर्ववेदाय नमः ॐ अथ प्रार्थयेत ॐ बृहन्नेत्रोऽथर्ववेदोऽनुष्टुभो दुर्दैवतः वैशम्पायन विप्रेन्द्र ऋत्तिक्त्वं मे मखे भव उत्तरकलश अथर्ववेदाय नमः नमस्करोमि पूजितोऽसि क्षमस्व ॐ ईशानकोणे शान्तिकलशदेवतानां पूजनम् ॐ वरुणस्योत्कम्भ नमसि वरुणस्य स्कम्भ सर्जनीस्तो वरुणस्य रेदसदन्यसि वरुणस्य रेदसद नमसि वरुणस्य रेदसद नम सीदम् ईशानकोणस्थितम् शान्तिकलशवरुणाय नमः इहागच्छ इह तिष्ठ यावत् पूजां करोमि तावत् त्वं सुस्थिरो भव सुप्रसन्नोऽसु वरदो भव ॐ वरुणाय नमः अथ प्रार्थयेत नमो नमस्ते स्फटिकप्रभाय सुश्वेतहाराय सुमङ्गलाय सुपाशस्ताय शासनाय जलाधिनाथाय नमो नमस्ते पाशपाणे नमस्तुभ्यं पद्मिनी जीवनायकम् यावत् कर्मसमाप्तिः स्यात् तावत् त्वं सुस्थिरो भव सुप्रसन्नो सुवरदो भव ॐ वरुणाय नमः अर्घदेवतानां पूजनम् ॐ त्रिपादूर्ध्व उदयत्पुरुखः पादोऽस्य हा भवत् पुनः ततो पिकमङ्गग्रामत्ताशन नशने अभि अर्घस्थितम् देवताभ्यो नमो नमः इहागच्छ इह तिष्ठ ॐ धेनुमुद्राम् अमृतीकृत्याम् अङ्कुशमुद्रायां प्रदर्श्य मत्स्यमुद्राम् आच्छाद्य शङ्खमुद्रां प्रदर्श्य ॐ अर्घस्थितदेवेभ्यो नमो नमः सर्वतीर्थेभ्यो नमः पूजितोऽसि क्षमस्व गङ्गे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु नमस्करोमि ॐ इमं मे वरुणसुहृदि भवमदीया च मृणय वामवसुरा च किं त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दना मृत्योर्मुक्षीयम प्रेतात ॐ प्रणतापोक्षणि देवताभ्यो नमो नमः पूजयामि नमस्करोमि अग्निपूजनम् हाम्रो यहाँको समय भयो अब ॐ
पूर्वे शुरुआत कर रहे हो ओम मा पूर्वे इंद्राय नमः इंद्रं पूजयामि ओम मा दक्षिणे यमाय नमः यमं पूजयामि पश्चिमे ओम वरुणाय नमः वरुणं पूजयामि उत्तरे सोमाय नमः सोमं पूजयामि आग्नेय दिशे अग्नये नमः अग्निं पूजयामि नैऋत्यां नृतये नमः नृतिं पूजयामि ओम वायव्यां वायवे नमः वायुं पूजयामि ईशान्यां ईश्वराय नमः ईश्वरं पूजयामि ओम मध्ये विष्णवे नमः यज्ञनारायणाय नमः यज्ञनारायणं पूजयामि आशुर्भवभाजरवन्नम् त्रेदुर्भवसुकदस्तोमग्नेः पुरीखवाहनः अग्नये नमः अग्निं पूजयामि सर्वोपचारार्थे गन्धाक्षतपुष्पाणि समर्पयामि नमस्करोमि ओम मां पृष्ठो दिवि पृष्ठो अग्निः पृथिव्यां पृष्ठो ओखधीराविवेश वैश्वानरः सहसा पृष्ठो सनु दिवा सरिगस्पातु नक्तम् नमोस्तुनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोर्वाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः ओम मूर्धानन्दिवो अरविं पृथिव्यां वैश्वानरमृत आजातमग्निम् कविघ्नो सम्राजमदिधिञ्जनानामा सन्ना पात्रं जनयन् देवाः ओम मर्माणि देव मर्मणा चालयामि सोमस्वा राजा मृतेना नमस्ताम् उरुर्भरियोर्वरुणस्ते गृणमुदयम् तन्त्रान् देवा मदन्तो ओम कवचाय ओम ओम विश्वदो बाहुर्विश्वदस्पात सम्बाहुल्यां समदिधं पदद्रव्या वा भूमि जनदेव एकः उपराय मानस्तो केतनै मानायुधिमानो गोगमानो अश्वैगुलीरिका मानो पीरान्रभामिनो बदीर्य विमन्दः सदविद्वाहवामहे वस्त्राय फट ओम ध्याय नित्यं महेशं रजदिगिरिनिभं चारुचन्द्रावतंसं रत्नाकलपोज्ज्वलाङ्गं वर्षमृगवरावीर्यस्तं प्रसन्नं परमासीनं समन्धास्तु मम वरकरैर्यकृतिं प्रसानम् विश्वाद्यं विश्ववन्द्यं निखिलवदारं पञ्चवक्त्रं त्रिनेत्रं वन्दे देवमुमापतिं सुरगुरुं वन्दे जगत्कारणं वन्दे पन्नगभूषणं मृगधरं वन्दे पशूनां पतिं वन्दे सूर्यशशाङ्कवनिलयनं वन्दे मुकुन्दप्रियम् वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करम् नमः सम्भवाय च मयो भवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवकराय च तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् नमस्ते सुब्रह्मण्य भवतो दैघवे नमः बाहुभ्यां तदे नमः जाते दुरशिवा तनु रघोरा पापकाशिनी तया नस्तन्वा सन्तमया गिरिसन्ता विचाकषे ज्यामि गङ्गिरिसन्तास्ते विवर्गस्तवे शिवाङ्गिरितदाङ्गुरु मायि कोसि गुरुखं जगदाशिने नमतु सात्वा गिरिसाक्षा वदामसि यथा नः सरणमिच्छदयक्षकौ सुमना चतदिवग्रा प्रथमो दैव्यो विघक आयुश्चरलाञ्चलं वयं सर्वाश्च जातु धान्यो धराचीः पराशुभ अशौचताम्रो अरुणौमङ्गलः जे चैनकौरुदाभितो दिक्षिदाशो वैखाकुहेरयीमहे अशौचो वसुपति नीलग्रीवो विलोहितः उदयनं गोपादृशन्नृशन्नदहार्य श्रेष्ठो मृणयादि नः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीरुगे अथोजे अशशतमान् अन्तेभ्यो करन्नमः प्रमुञ्च धन्वरस्तं वयोरात्मर्जन्म जाष्टदे असैकवः पराता भगवो भवः विजयं धनुः कवर्दिनो विशल्यो बाणवावतराने षण्णशजायिघवः पुरुष्य निघङ्गदे जाते द्रुम्मे दृष्टमास्ते बहुवते धनुः तयास्मान् विश्वदस्तमैष्मया परिभुजा परिते धन्वनो हि तिरस्मान् विणिङ्गदिशद
अघोरेभ्य अघोरेभ्य घोर घोर तरेभ्य सर्वेभ्य सर्वशर्वेभ्य
अथ महाकाली महालक्ष्मी महासरस्वती ध्यानम् खड़गम् चकरगदेषु चाप परिघान् चोलम्बुशुण्डिं शिरः शङ्खं सन्दधतिं करैस्त्रिनयनां सर्वाङ्गभूषावृतां नीलाश्मद्युतिमास्य पाददशकां सेवे महाकालिकां यामस्तौ स्वपिते हरौ कमलजो हन्तुं मधुं कैटभम् महाकाल्यै नमः अक्षसरक्परशुङ्गदेषु कुलिशं पदमं धनुष्कुण्डिकां दण्डं शक्तिमशिञ्च चर्मजलजं घण्टांशुराभाजनं शूलं पाशसुदर्शने च ददतीं हस्तैः प्रसन्नाननां सेवे सैरिवमर्दिनीमिह महा लक्ष्मीं सरोजस्थितां श्रीमहालक्ष्म्यै नमः घंटा शूलहलानि शङ्कमुशले चकरं धनुस्सायकं हस्ताब्जैर्दधतीं गणान्तविलसत् चेतांशुतुल्यप्रभां गौरी देह समुद्भवां त्रिजगता माधारभूतां महां पूर्वामत्र सरस्वती मनुभजे शुम्भादिदैत्यार्दिनीं ॐ महालक्ष्म्या सरस्वत्यै नमः बटुक भैरव ध्यानम् करकलित कपाल कुण्डली दण्डपाणि स्तरुण तिमिर नील व्याल यज्ञोपवीति क्रतु समय सपर्या विघ्न विच्छेद हेतुर् जयति बटुकनाथ सिद्धिद साधकानां ॐ भूर्वा स्वाहा बटुक भैरवाय नमः नमस्करोमि ॐ अश्व श्री चंडी कवचस्य ब्रह्मर्षि अनुष्टुप् छन्दः चामुण्डा देवताङ्गन्या सूक्तमातरो बीजं दिगवन्त देवतास्तत्त्वं श्री जगदम्बा प्रीत्यर्थे सप्तशते पाठाङ्गत्वेन होमार्थे पाठे विनियोगः ॐ नमश्चण्डिकायै मार्कण्डेय उवाच ॐ यद्गुह्यं परमं लोके सर्वरक्षाकरं नृणां यन्न कश्चिद् आख्यातं तन्मे ब्रूहि पितामह ब्रह्मोवाच अस्ति गुह्यतमं विप्रा सर्वभूतोपकारकं देव्यास्तु कवचं पुण्यं तच्चरणस्व महामुने प्रथमं शैलपुत्री च द्वितीयं ब्रह्मचारिणीं तृतीयं चन्द्रघण्टेति कूष्माण्डेति सुहृदकं पञ्चमं स्कन्दभातेति षष्ठं कात्यायनीति च सप्तमं कालरात्रीति महागौरीति चाष्टमं नवमं सिद्धिधात्री च नवदुर्गा प्रकृतिदाः उक्तान्येतानि नामानि ब्रह्मणैव महात्मनाम् अग्निनादयमानस्तु शत्रुमध्ये गतोरणे विषमे दुर्गमे चैव भयार्ता शरणं गताः तदेषां जायते किञ्चिदशुभ मरणसङ्कटे नावदं तस्य पश्यामि शोकदुःखभयं नहि यैस्तु भक्त्या स्मृता नूनं तेषां वृद्धिप्रजायते हे त्वां स्मरन्ति देवेशि रक्षते तान् संशयः प्रेतसंस्थातु चामुण्डा वाराही महिषासनाम् ऐन्द्रिकस्य मारुडा वैष्णवी गरुडासनाम् माहेश्वरी वृषारूढा कौमारी शिखराहनां लक्ष्मी पद्मासना देवी पद्मास्तारिप्रिया श्वेतरूपधरा देवी ईश्वरी वृषभाहनां ब्राह्मी हंससमारूढा सर्वावरणमुश्रिताम् इत्येतामातरस्तर्वाः सर्वयोगसमन्विताः नानावरणशोभाढ्या नानारत्नोपशोभिताः दृश्यन्तिरतमारूढा देव्य क्रोधसमाकुलाः शङ्खं चक्रं गदां शक्तिमहलं च मुसलायुधं केटकं तोमरं चैव परशुं पाशमेव च कुन्तायुधं त्रिशूलं च शार्ङ्गमायुधनुत्तमं दैत्यानां देहनाशाय भक्तानां भवयाय च धारयन्त्यायुधानि इत्थं देवानां चेताय वै नमस्तेऽस्तु महारौद्रे महाघोरपराक्रमे महाबले महोत्साहे महाभयविनाशिनी त्राहि मां देवि दुष्प्रेक्षि शत्रूणां भयवर्धिनी प्राच्यां रक्षतु मामेन्द्रि आग्नेयाम् अग्निदेवताम् दक्षिणे वतु वाराही नैऋत्यां खड्गधारिणीं प्रदीच्यां वारुणी रक्षतु वायव्यां मृगवाहिनीम् उदीच्यां पादकौमारी ऐशान्यां शूलधारिणीं ऊर्ध्वं ब्रह्माणि मे रक्षतिस्ताद् वैष्णवी तथा एवं दश दिशो रक्षेत् चामुण्डा शोवाहनाम् जया मे चाग्रतः पातु विजया पातु वृषतः अजिता वाम पार्श्वे तु दक्षिणे चापराजिता शिखामुद्योत्नी रक्षेतु मा मूर्ध्नि व्यवस्थिता
मालाधरी ललाटे च प्रभो रक्ष्य तेजस्विनी त्रिनेत्रा च पूर्वोर्मध्ये यम घंटा जनाशिके शंकिनी चक्षुषोर्मध्ये श्रोत्रयोर्द्वारवासिनी कपोलौकालिका रक्षित कर्मोण हेतुशांकरी नासिकायां सुगंधा चोत्तरोष्ठेषुर्जिगां अधरे चामृतकला जिह्वायां च सरस्वती दन्तानक्षतकौमारी कण्ठदेशेतुचण्डिकां खण्डिकां चतुर्घण्टा च महामाया च तालुके कामाक्षी जिह्वमरक्षद्वाचं मे सर्वमङ्गलां ग्रीवायां पत्रकाली च पृष्ठवंशे धनुधरीं नीलग्रीवा वैकण्ठे रङ्गां नलकूवरीं स्कन्दयोः खड्गिनी रक्षद्बाहू मे वददारिणीं हस्तयोर्दण्डिनी रक्षेदम्बिका चाङ्गुलिसुजां नगाञ्चूलेश्वरी रक्षद्कुक्षौ रक्षदकुलेश्वरीं स्तनौ रक्षन्महादेवी मनःशोकविनाशिनीं हृदये ललितादेवी उदरेषुधारिणीं नाभौ च कामिनी रक्षद्गुह्यं गुह्येश्वरीदां भूतनाकामि कामेढ्रं बुधे मैषवाहिनीं कट्यां भगवती रक्षिज्जानुनी विन्ध्यवासिनीं जग्गे महामला रक्षित्सरोकां प्रदायिनीं कुलपयोर्नारसिंही च पादपृष्ठे तैजसीं पादाङ्गुलीषु श्रीरक्षित्पादादत्तोर्वासिनीं नखान्तौष्णाकराली च केशाश्चैभोर्ध्वकेशिनीं रोमकोपीषु कौवेतुचम्बाकेश्वरीदां रक्तमज्जावसामान्सान्निस्तिलीधासुमार्वतीम् अन्त्राणिकाररात्रिश्च वित्तं चम्बुडेश्वरीं पद्मावती पद्मकोशिकपे चूडामणिस्तदां ज्वालामुखी नखज्वालामवेद्या सर्वसन्दिषु शुक्रं ब्रह्माणि मे रक्षिच्छां छत्रैश्वरीदां अहंकार मनोबुद्धिं रक्षण मे धर्मधारिणीं प्राणापानुधाव्यानुदानं च समानकं वज्रस्था च मे रक्षत् प्राणं कल्याणशोभना रजे रूपे जगन्तेज शब्दे स्पर्शे च योगिनीं सत्त्वं रजस्तमश्चैव रक्षेन्नारायणी सदा आयु रक्षत वाराही धर्मं रक्षत वैष्णवीं यश कीर्तिं च लक्ष्मीं च धनं विद्यां च सकृणीं गोत्रमिन्द्राणि मे रक्षत पशून् मे रक्षत चण्डिकें पुत्रान् रक्षेन् महालक्ष्मीर्भार्यां रक्षत वैरवीं पन्थानं सुता रक्षेन् मार्गं क्षेमकृतिदां राजद्वारे महालक्ष्मीर्विजया सर्वदस्तिदां रक्षाहीनं तु यत्स्थानं प्रवर्जितं कवचेन्तुं तत्सर्वं रक्षत मे देवी जयन्ती पावनाशिनीं पदमेकं न गच्छेत्तु यदिच्छेच्छुभमात्मनः कवचेनाभितो नित्यं यत्र यत्रैव गच्छति तत्र तत्रार्धलावश्च वियस्थार्वकामिकः यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितं परमैश्वर्यमतुलं प्राप्स्यते भूतले पुमान् निर्भयो जायते मर्त्यसङ्ग्रामे शपराजितः वैलोक्यद्भवेत् पूज्य कवचेनाभितः पुमान् जन्तुदेव्याः कवचं देवानां दुर्लभं यः पठेत् प्रतो नित्यं प्रसन्नं श्रद्धयान्वितः दैवीकला भवेत् तस्य त्रैलोक्ये शपराजितः जीवेद् वर्षतं सागरमुपमृत्युविवर्जितः नश्यन्ति व्याधे सर्वे लूताविस्फुटगादयः स्थावरं जङ्गमं चैव कृत्रिमं चापि यद्विषम् अभिचारयन् सर्वाणि मन्त्रयन्त्राणि भूतले भोजराख्ये च राष्ट्रेव जलयाश्चोपदेशिकाः सौजाकुलझामाला डाकिनी शाकिनीताम् अन्तरिक्षराघोरा डाकिनश्च महाबलाः ग्रहभूतपिशाचाश्च यक्षगन्धर्वराक्षिताः पर्मलाक्षितवेदाः कूष्माण्डाभैरवादयः नश्यन्त्रनाथस्य कवचरिसंस्थे मानोन्नतिर्भवेद्राज्ञस्तेजोवृत्तिकरं परं निर्जावर्तदेशोऽपि कीर्तमण्डितभूतले जपेत् सप्तशतं चण्डीं कृत्वा च कौसुम्भुनां यावत् भूमण्डलं दत्ते शशैलवनगाननं नावत् तिष्ठन् वेदिन्यां सन्दति पुत्रपौत्रिकी देहान्ते परमवस्थानमिस्तुरैरपि दुर्लभं प्राप्नोति पुरुषो नित्यं महामाया प्रसादतः लभते परमं रूपं शिवेन सामोदते श्री वराहपुराणे हरिहर ब्रह्म विरचिते देव्याः कवचम् जगदम्बार्पणमस्तु ओम अस्य श्री अर्घलास्तोत्रस्य विष्णुर्षिः अनुष्टुप् छन्दः श्री महालक्ष्मी देवता श्रीगदम्बा प्रीत्यर्थे सप्तश्री पाठाङ्गत्वेन हवनार्थे पाठाङ्गत्वेन पाठे विनियोगः ओम नमश्चण्डिकायै मार्कण्डेय उवाच ओम जयन्ती मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवादाद्रि स्वाहा सुधा नमोस्तु दे जय त्वं देवी चामुण्डे जय भूतार्तिहारिणी जय सर्वगते देवी कालरात्रि नमोस्तु दे मधुकैटभ विद्रा विविधात्रि वरदे नमः रूपं देहि जयं देहि यशो देहि द्विषो दहि महिषासुर निर्णासि भक्तानां सुखदे नमः रूपं देहि जयं देहि यशो देहि द्विषो दहि रक्तबीजवदे देवी चन्नमण्ड विनाशिनी रूपं देहि जयं देहि यशो देहि द्विषो दहि शुम्भस्य विन शुम्भस्य धूम्राक्षस समर्दिनी रूपं देहि जयं देहि यशो देहि द्विषो दहि वन्दिताङ्गुलियुगे देवी सर्वसौभाग्यदायिनी रूपं देहि जयं देहि यशो देहि द्विषो दहि अचिन्त्यरूपतर्ते सर्वसत्त्व विनाशिनी रूपं देहि जयं देहि यशो देहि द्विषो दहि हृदेभ्य सर्वदा भक्त्या चण्डिके द्रुतापहे रूपं देहि जयं देहि यशो देहि द्विषो दहि सुमद्यो भक्तिपूर्वं तां चण्डिके व्याधिनाशिनी रूपं देहि जयं देहि यशो देहि द्विषो दहि चण्डिके सुतमेत्वामर्चन्ति ह भक्तिदः रूपं देहि जयं देहि यशो देहि द्विषो दहि देहि सौभाग्यमारोग्यं देहि मे परमं सुखं रूपं देहि जयं देहि यशो देहि द्विषो दहि विदेहि दुष्टां नाशं विदेहि बलमच्चुकैः रूपं देहि जयं देहि यशो देहि द्विषो दहि विदेहि देवि कल्याणं विदेहि परमां श्रियं रूपं देहि जयं देहि यशो देहि द्विषो दहि सुरासुरशिरोनिगुश्चरणेऽम्बिके रूपं देहि जयं देहि यशो देहि द्विषो दहि विद्यावन्तं यशस्वन्तं लक्ष्मीवन्तं जनं गुरु रूपं देहि जयं देहि यशो देहि द्विषो दहि
प्रचंडतितर्वग्ने चंडिके प्रणतायमे रूपं देहि जयं देहि यशो देहि द्विषो जहि चतुर्भुजे तत्र संसदे परमेश्वरी रूपं देहि जयं देहि यशो देहि द्विषो जहि कर्णे न संसदे देवि शश्वत भक्ताश्नामिके रूपं देहि जयं देहि यशो देहि द्विषो जहि हिमाचलस्थानात संसदे परमेश्वरी रूपं देहि जयं देहि यशो देहि द्विषो जहि इंद्राणि प्रतिशत भाव पूजते परमेश्वरी रूपं देहि जयं देहि यशो देहि द्विषो जहि देवि प्रचंड दुर्दंड दत्तदर्प विनाशिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि देवी भक्तन नाम दत्तानंदो देम्बिके रूपं देहि जयं देहि यशो देहि द्विषो जहि पत्नी मनोरमां देहि मनोवृत्तां सारिणी सारिणीं दुर्ग संसार सागरस्य क्रोधवान् इदं स्तोत्रं पठित्वा त्वमा स्तोत्रं पठेन्द्रहं सतु सप्तविंश संख्या प्रमाप्नोति संपदाम् ओम श्री मार्कण्डेय पुराणे अर्घला स्तोत्रं जगदम्बार्पणमस्तु अथ कीलकस्तोत्रम् ओम अस्य श्रीकीलकमन्त्रस्य शिवर्षिः अनुष्टुप् छन्दः श्री महासरस्वती देवता श्री जगदम्बा प्रीत्यर्थे सप्तशति पाठाङ्गत्वेन हवनार्थे पाठे विनियोगः ओम नमश्चण्डिकायै मार्कण्डेय उवाच ओम विशुद्धज्ञान देहात्रिवेदी पितक्षुषे त्रय प्राप्ति निमित्ताय नमः सोमारधारिणे सर्वमेतद्विज्ञानीया मन्त्राणाम् अभिकीलकम् सोऽपि क्षेमम् आप्नोति स्तुतम् जाप्यतत्परहम् सिद्ध्यन्तुच्चाटनाधीनि वस्तूनि जगलान्यपि एतेन स्तुवतां देवी स्तोत्रमात्र सिद्ध्यति न मन्त्रो नौषधम् तत्र न किञ्चित् विभिद्यते विना जाप्यति सिद्धेत सर्वमुच्चाटनादिकम् समग्रान्यपि सिद्ध्यन्ति लोकशङ्का मिमामरहम् कृत्वा निमन्त्रयामास सर्वमेदमिदं शुभम् स्तोत्रम् वै चण्डिकायास्तु तच्च गुप्तम् चकारसहम् समाप्तिर्न स पुण्यस्य ताम् यदा वन्दिनेन्द्रणाम् सोऽपि क्षेमवाप्नोति सर्वमेव संशयाम् कृष्णायां वा चतुर्दश्यामष्टम्यां वा समाहितम् तदाति प्रतिगृह्णाति नान्यथैषा प्रसीदति इत्थम् रूपेण कीलेन महादेवेन कीलितम् यो निष्कीलां विदायेनां नित्यमजमृतसंवृतम् स सिद्धसरणसोऽपि गन्धर्वो जायतेन्द्रहम् न चैवाप्यणतस्तस्य भयम् क्वापीह जायते नापमृत्युमशय्याति मृतो मोक्षम् आप्नुयात् ज्ञात्वा प्रारभ्य कुर्वेतन कुर्वाण विनश्यते तो ज्ञात्वा असम्पन्नमिदं प्रारभ्य देवदैः सौभाग्याति किञ्चित् दृश्यते लल्लाजने तत्सर्वं तत्प्रसादेन तेन जाप्यमिदं शुभं क्षणैस्तु जप्यमानेऽस्मिन् स्तोत्रे सम्पत्तिरुच्चकैः भवत्येव सम्प्रसादितः प्रारभ्यमेव तत् ऐश्वर्यमित्प्रसादेन सौभाग्यारोग्यसम्पदां शत्रुहानि परो मोक्षस्तुयसे स्तूयसे स्तूयते स्थानकिञ्जनैः ॐ मा देव्याः भगवत्याः कीलकस्तोत्रम् जगदम्बार्पणमस्तु ॐ मां अथ प्रार्थयेत ॐ मां यस्तोत्रपाठे जगदम्बिके मयां विसर्गबिन्दुक्षरहीनमीरितम् तदस्तु सम्पूर्णमुपाप्रसादतः सङ्कल्पसिद्धिश्च ममैव जायताम् यदक्षरपदभ्रष्टम् स्वरव्यञ्जनवर्जितम् तत्सर्वम् क्षम्यताम् देवी प्रसीद परमेश्वरीम् अज्ञानात् विस्मृतेर्भ्रान्त्या यन्न्यूनमधिकम् कृतम् विपरीतम् तु यत्सर्वम् क्षम्यताम् परमेश्वरी जगदम्बार्पणमस्तु पुष्टिवर्धनम् मौर्वारुकमिव वन्दनान् मृत्योर्भक्षीयमामृतातो ॐ जजामहे सुगन्धिं पुष्टिवर्धनं मौर्वारुकमिव वन्दनान् मृत्युर्मुक्षीयमामृतातो शिवाय स्वाहा ॐ त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनं मौर्वारुकमिव वन्दनान् मृत्युर्मुक्षीयमामृतातो ॐ शिवाय स्वाहा ॐ त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनं मौर्वारुकमिव वन्दनान् मृत्युर्मुक्षीयमामृतातो ॐ शिवाय स्वाहा ॐ त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनं मौर्वारुकमिव वन्दनान् मृत्युर्मुक्षीयमामृतातो ॐ शिवाय स्वाहा ॐ त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनं मौर्वारुकमिव वन्दनान् मृत्युर्मुक्षीयमामृतातो ॐ शिवाय स्वाहा ॐ त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनं मौर्वारुकमिव वन्दनान् मृत्युर्मुक्षीयमामृतातो ॐ शिवाय स्वाहा ॐ त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनं मौर्वारुकमिव वन्दनान् मृत्युर्मुक्षीयमामृतातो ॐ शिवाय स्वाहा ॐ त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनं मौर्वारुकमिव वन्दनान् मृत्युर्मुक्षीयमामृतातो ॐ शिवाय स्वाहा ॐ त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनं मौर्वारुकमिव वन्दनान् मृत्युर्मुक्षीयमामृतातो ॐ शिवाय स्वाहा ॐ त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनं मौर्वारुकमिव वन्दनान् मृत्युर्मुक्षीयमामृतातो ॐ शिवाय स्वाहा
ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनं उर्वारुकमिव वंदना मृत्युर्मुक्षीयमानदातो ओम शिवाय स्वाहा ओम सर्वमंगलमांगल्ये श्री सर्वार्थसाधिके शरण्ये त्र्यंबके गौरी नारायणी नमोस्तुते स्वाहा ओम सर्वमंगलमांगल्ये श्री सर्वार्थसाधिके शरण्ये त्र्यंबके गौरी नारायणी नमोस्तुते स्वाहा ओम सर्वमंगलमांगल्ये श्री सर्वार्थसाधिके शरण्ये त्र्यंबके गौरी नारायणी नमोस्तुते स्वाहा ओम सर्वमंगलमांगल्ये श्री सर्वार्थसाधिके शरण्ये त्र्यंबके गौरी नारायणी नमोस्तुते स्वाहा ओम सर्वमंगलमांगल्ये श्री सर्वार्थसाधिके शरण्ये त्र्यंबके गौरी नारायणी नमोस्तुते स्वाहा ओम सर्वमंगलमांगल्ये श्री सर्वार्थसाधिके शरण्ये त्र्यंबके गौरी नारायणी नमोस्तुते स्वाहा ओम सर्वमंगलमांगल्ये श्री सर्वार्थसाधिके शरण्ये त्र्यंबके गौरी नारायणी नमोस्तुते स्वाहा ओम सर्वमंगलमांगल्ये श्री सर्वार्थसाधिके शरण्ये त्र्यंबके गौरी नारायणी नमोस्तुते स्वाहा ओम सर्वमंगलमांगल्ये ओम श्रीष्टते लक्ष्मीश्च वद्या बहुरात्रे पार्श्वे नक्षत्राणि रूपम श्रीरौव्यत्तम विष्णुनिखानाम् मयिखान सर्वलोकम् मयिखान स्वाहा ओम पावकानः सरस्वती बाजेभिर्बाजिनीवती यज्ञम् वष्टुदीया वसुः स्वाहा ओम नमः शंभवाय चमयो भवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ
ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे स्वाहा कात्यायनाय विद्महे कन्याकुमारी च धीमहि तन्नो दुर्गे प्रचोदयात् स्वाहा स्वाहा पशुपतिनाथाय स्वाहा पशुपतिनाथाय स्वाहा गुहे कालीदेव्यै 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 स्वाहा ॐ गोरखनाथाय स्वाहा गोरखनाथाय स्वाहा गोरखनाथाय स्वाहा गोरखनाथाय स्वाहा ॐ विश्वरूपाय स्वाहा विश्वरूपाय स्वाहा विश्वरूपाय स्वाहा ॐ वत्सलेश्वरी देव्यै स्वाहा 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 वासुकी नागराजाय स्वाहा वासुकी नागराजाय स्वाहा वासुकी नागराजाय स्वाहा ॐ उन्मत्त भैरवाय स्वाहा उन्मत्त भैरवाय स्वाहा उन्मत्त भैरवाय स्वाहा ॐ कीर्तिमुख भैरवाय स्वाहा कीर्तिमुख भैरवाय स्वाहा कीर्तिमुख भैरवाय स्वाहा ॐ पटुक भैरवाय स्वाहा पटुक भैरवाय स्वाहा भैरवाय स्वाहा ॐ काल भैरवाय स्वाहा काल भैरवाय स्वाहा काल भैरवाय स्वाहा ॐ स्वैत भैरवाय स्वाहा स्वैत भैरवाय स्वाहा ॐ आकाश भैरवाय स्वाहा आकाश भैरवाय स्वाहा ॐ आकाश भैरवाय स्वाहा ॐ
Om Kailas Pravataya Swaha Kailas Manasarovaraya Swaha Om Mahadevaya Swaha Kedarnathaya Swaha Duleswaraya Swaha Om Asapureswaraya Swaha Dwadasa Jyotirlingabhyo Swaha Om Mama Yajamanasya Ishtadevatabhyo Swaha Mama Yajamanasya Kuladevatabhyo Swaha Mama Yajamanasya Ishtadevyai Swaha Kuladevyai Swaha Mama Yajamanasya Pitridevatabhyo Swaha Om Mamurdhanandivo Aratim Prithivya Paishvanara Vrita Jatamaglim Kavitu Samrajamakitin Janana Masanna Patranjana Yanta Deva Purna Dharmi Parapata Supurna Unarapata Vasaneva Vikrina Maha Ikamur Jagdusha Dagrato Adaparatarahutevahutevachatarodatkamait Sosya anirishadaye kumbyaidaravyopahanti purna Dharvibarapatasupurna punarapato Vasaneva pikrina vahaikamura jagkumshadagarato Swaha Jai Ganesha Jai Ganesha Jai Ganesha Deva Jai Ganesha Jai Ganesha Jai Ganesha Deva Mata Gauri Parvati Pitamaha Deva Mata Gauri Parvati Pitamaha Deva Ekadanta Dayavanta Chara Bhujadhari Ekadanta Dayavanta Chara Bhujadhari Mathe Partilaka Sohe Mutaki Savari Jai Ganesha Jai Ganesha Jai Ganesha Deva Mata Gauri Parvati Pitamaha Mahadeva, Mara Chare, Pula Chare, Aura Chare Meva, Mara Chare, Pula Chare, Aura Chare Meva, Laduvanaka Bhoga Lage Santa Kare Seva, Jai Ganesha, Jai Ganesha, Jai Ganesha Deva, Mata Gauri Parvati Pita Mahadeva, Andhe ko akadeta kori na ko kaya, Andhe ko akadeta kori na ko kaya, Panjan ko putra deta nirdana ko maya, Jai Ganesha, Jai Ganesha, Jai Ganesha Deva, Mata Gauri Parvati Pita Mahadeva, Mata Gauri Parvati Pita Mahadeva, Om Jaya Shiva Omkara, Prabhu Hara Bhaja Omkara, Brahma Vishnu Sadashiva, Bhole Bhole Nata Mahadeva, Ardhangi Dara, Om Hara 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 Mahadev, Ekanana Chaturanana Panchanana Raje, Shiva Panchanana Raje, Aumsasana Garudasan, Aumsasana Garudasan, Vrishava Anasadhi, Om Hara Hara Dvaya bhuja chara chatura Chandana Mrigamada Chanda Keshara Mrigamada Chanda Bhude Shubhakari Om Hara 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 Mahadev Shvetambara Pitambara Bhagambara Ange Shiva Bhagambara Ange Sanakadika Brahmadika Sanakadika Prabhutadika Bhutadika Sange Om Hara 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 Mahadev Karamadhesa Kamandala Chakra Trishula Narata Shiva Chakra Trishula Narata Jaga Karata Jaga Bharata Sukha Karata Dukha Harata Jaga Balana Karata Om Hara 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 Mahadev Brahma Vishnu Sada Shiva Janata Aviveka Shiva Janata Aviveka Pranavakshara Ke Madhe Omkareshwara Madhe Yeti No Yeka Om Hara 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 Mahadev Kashi Me Vishwanatha Virajita Nando Brahmachari Shiva Bhole Brahmachari
నితౌట భోగలగావత శివదిక దర్శన పావత మహిమా అతి భారీ ఓం హర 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 మహాదేవ్ త్రిగుణస్వామి దికి ఆరతి గోకోయి నరగావే శివజో సుందర గావే మనసే గావే కహత శివానంద స్వామి భజత హరి హర స్వామి మనవాంఛిత ఫల పావే ఓం హర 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 మహాదేవ్ జయ అంబె గౌరీ మయ జయ శ్యామ గౌరీ తుమ కో నిషది న ధ్యావంత మయ్యాజి కో నిషది న ధ్యావంత హరి బ్రహ్మ శివరి ఓం జయ అంబె గౌరీ మాఘ సింధూర విరాజత టీకో మృగ మదకో మయ్యాజి కో మృగ మదకో ఉజ్వల సేదో నైనా నిర్మల సేదో నైనా చంద్రవదన నీకో ఓం జయ అంబె గౌరీ కనక సమాన కలేవర రక్తాంబర రాజే అయ్య రక్తాంబర రాజే రక్త పుష్పగల మాల పుష్పగల మాల కంఠన పరసాదే ఓం హర హర ఓం జయ అంబె గౌరీ కే హరి వాహన రాజప ఖడ్గ కపర ధారి అయ్య ఖడ్గ కపర ధారి సుర నర ముని జన సేవక సుర నర ముని జన సేవక దినకే దుఃఖ హారి ఓం జయ అంబె గౌరీ కానన కుండల శోభిత నాథాగ్రే మోతి మయ్య నాథాగ్రే మోతి కోటిక చంద్ర దివాకర కోటిక చంద్ర దివాకర సమరాజత జ్యోతి ఓం జయ అంబె గౌరీ శుంభని శుంభ విహారే మహిషాసురగాతి మయ్య మహిషాసురగాతి ధూమ్ర లోచన నైనా ధూమ్ర విలోచన నైనా నిషది నమల మాతి ఓం జయ అంబె గౌరీ చౌషక యోగిని గావల గావత నృత్య కరత భైరో మయ్య నృత్య కరత భైరో భాజత తాళ మృదంగ భాజత ఢోల మృదంగ ఔర్భాజత డమరు ఓం జయ అంబె గౌరీ పూజాచారతి శోభిత మన ముద్రాధారి మనవాంఛిత ఫల పావత మనవాంఛిత ఫల పావత సేవక నర నారి ఓం జయ అంబె గౌరీ కంచన ధార విరాజత అగర కపుర భాతి మయ అగర కపుర భాతి శ్రీమాలకే తుమి రాజత శ్రీమాలకే తుమి రాజత కోటి రతన జ్యోతి ఓం జయ అంబె గౌరీ శ్రీ అంబె జికి ఆరతి జో కోయి నర గావే శివ జో నై నర గావే కహత శివానంద స్వామి భజత హరి హర స్వామి మనవాంఛిత ఫల పావే ఓం జయ అంబె గౌరీ ఓం జయ అంబె గౌరీ కపూర గౌరంగ కరుణావతారం సంసార సారం భుజగేంద్రారం సదావసన్నం హృదయారవిందే నమామీ సైతం త్వమేవ మాతా చ పితా త్వమేవ త్వమేవ వంద్యో చ సఖా త్వమేవ త్వమేవ విద్యా ద్రవిడం త్వమేవ త్వమేవ మనసేంద్రియేర్వా బుద్ధ్యాత్మనా వా ప్రకృతి సకలం పరస్మై నారాయణాయ అజితం కేశవం రామ నారాయణం కిమరామోదరం వాసుదేవం శ్రీధరం మాధవం గోపికావల్లవం జానకి నాయకం రామచంద్రం హరే రామ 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 హరి హరి హరే కృష్ణ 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 హరి హరే రామ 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 హరి హరి హరే కృష్ణ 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 హరి జై జగదంబా జై జగదంబా జై జగదంబా జై జగదంబా జై పశుపతినాథ భగవాన్ కీ జయ కుయేశ్వరి మాతా కీ జయ దక్షిణ కాళీ మాతా కీ జయ మనోకామనా దేవీ కీ జయ కాళీంచ భగవతీ కీ జయ దేవేశ్వర మహాదేవ కీ జయ ధూళేశ్వర మహాదేవ కీ జయ పశుపతినాథ మహాదేవ కీ జయ నమః పార్వతీ పతయే హర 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 మహాదేవ శంభో ఆర్తి జలైన శీతలీకరణ పుష్పై దేవతానాం అభివందనం తమారోగ్యార్థే స్వ ఆత్మ అభివందనం.
वन्दनं प्रतिवन्दनं मां ॐ मा करो प्रक्षाल्य मन्त्रपुष्पाञ्जलीनां ध्यायेत समय कामान काल कामाय वयम् कामेश्वरो वैश्रवणोदातु कुबेराय वैश्रवणाय महाराजाय नमः ओम स्वस्ति साम्राज्यं भोज्यं स्वराज्यं वैराज्यं पारमेश्यं राज्यं महाराज्यमाधिपत्यमयं समन्तवर्याय स्यात् सार्वभौमस्सार्वाक्षान्तादापरार्थातो पृथिव्यै समुद्रपर्यन्ताया एकराडितदप्पेशश्लोको विहितो मरदप्रवेष्टारो मरुद्धस्यावसन् गृहे आवीक्षितस्य कामप्रेर्विश्वे देवाः सवाः सदैति ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् ॐ शुभगायै च विद्महे काममालिन्यै धीमहि तन्नो गौरी प्रचोदयात् ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो त्र प्रचोदयात् ॐ विश्वादश्चक्षुरुदः विश्वतो मुखो विश्वतो बाहुर्द विश्वतस्तात् सम्बाहव्यां धमति सम्पदत्रैर्द्या वा भूमिम् एकः ॐ सेवन्तिका बकुलचम्पकपाटलाब्जैर्पुण्णागजातिकरविरसालपुष्पैः बिल्वप्रभालतुलसीदलमालतीभिः स्त्वां पूजयामि जगदीश्वर मे प्रसीद इमानि पुष्पाणि मनोहराणि सुरासुराणामपि दुर्लभानि कल्पद्रुमानि द्रुमजानि तानि पुष्पाञ्जलिर्मेऽस्तु सुखाय नित्यम् नानासुगन्धपुष्पाणि देशकालोद्भवानि च पुष्पाञ्जलिर्मया दत्त ग्रहाण जगदीश्वर ग्रहाण परमेश्वर दीपाय नमः कलशाय नमः गणेशाय नमः साम्राश्राय नमः भगवत्यै गृहेश्वरी देव्यै नमः चरणकमलयोः मन्त्रपुष्पाञ्जलिं समर्पयामः प्रदक्षिणां यानि कानि च पापानि जन्मान्तरहृतानि च तानि तानि विनश्यन्तु प्रदक्षिणां पदे पदे अर्घनिवेदनम् गुरु अधिकृत्य त्वयि व्रतञ्च श्रद्धाञ्चोपै मे धेत्वा दीक्षितो अहम् स्वाहा ॐ जतेन्द्रश्च वायुश्च सम्यञ्चौ चरतः सः तल्लोकम् पुण्यम् प्रत्येकम् सुरसेदीर्न विधीयते स्वाहा ॐ जतेन्द्रश्च वायुश्च सम्यञ्चौ चरतः सः तल्लोकम् पुण्यम् प्रत्येकम् सुरसे जजत्र देवाः सः अग्निना स्वाहा पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतङ्गमय ॐ शान्तिः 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 ध्यानार्गम्या दत्तौ मया सहित प्रभो रमया सहित प्रभो गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगता सुखसम्पत्ते पुण्योऽहं तव दर्शनात् सर्वत्र सुखिनः सन्तो सर्वे सन्तु निरामयम् सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते नमः पार्वतीपतये हर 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 महादेव शम्भो आशीर्वचनम् ॐ आदितिर्दियौरादितिरन्तरिक्षमादितिर्माता स पिता स पुत्राः विश्वे देवा अदितिः पञ्च जना अदितिर्जातमदितिर्जानितवान् दीर्घायुस्त ओखदे खनिता जसमये च तवा खनाम्यहम् अथो त्वां दीर्घायुर्भूत्वा
शतवालेशाभिरोहतातम् शतमानं भवति शतायुर्वै पुरुषाः शतेन्द्रिय आयुरेवेन्द्रियं वीर्यमात्त्वन्धत्ते श्रीर्वर्जस्वमायुष्यमारोग्यमाविधाक्षो भवानं महीयते धनं धान्यं पशुं बहुपुत्रलाभं बहुपौत्रलाभं सदसंवत्सरं दीर्घमायुः